प्राणानां ग्रन्थिरसिविद्रुद्रो माविशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि त्वमग्नेऽध्युभिस्त्वमाशुषुक्षणिस्त्वमद्भ्यस्त्वमश्मनस्परि त्वं वनेभ्यस्त्वमौषधेभ्यस्त्वनृण नृपते जायसे शुचिः शिवेन मे सन्तिष्ठस्व स्योनेन मे सन्तिष्ठस्व सुभूतेन मे सन्तिष्ठस्व ब्रह्मवर्चसेन मे सन्तिष्ठस्व यज्ञस्यार्धे मनुसन्तिष्ठस्वोपते यज्ञ नम उपते नमः। ॐ सत्यं वरं वरगं सत्यगं सत्येन न सुवर्गाल्लोकाच्यवन्ते कदाचन सतागं हि सत्यं तस्मात् सत्ये रमन्ते तप इति तपो नानशनाः परं यद्धि परं तपस्तद्धुरदर्शं तद्धुरादर्शं तस्मात् तपसि रमन्ते दम इति नियतं ब्रह्मचारिणस्तस्मात् दमे रमन्ते शम इत्यरण्ये मुनयस्तस्मात् शमे रमन्ते दानमिति सर्वाणि भूतानि प्रशंसन्ति दानान्नाति दुश्चरं तस्मात् दाने रमन्ते धर्म इति धर्मेण सर्वमिदं परिगृहीतं धर्मान्नाति दुष्करं तस्मात् धर्मे रमन्ते प्रजनयते भोजागं सस्तस्मात् भोजश्चाः प्रजायन्ते तस्मात् भोजश्चाः प्रजनने रमन्ते अग्नजयत्याः तस्मादग्नज आधातव्या अग्निहोत्रमित्याह तस्मादग्निहोत्रे रमन्ते यज्ञजति यज्ञो हि देवा तस्माद्यज्ञे रमन्ते मानसमिति विद्वागुंसस्तस्माद्विद्वागुंस एव मानसे रमन्ते न्यासयति ब्रह्मा ब्रह्मा हि परः परो हि ब्रह्मा तानि वा एतान्यपराणि परागुंसिन्यास एवात्यरे च यद्य एवं वेदेत्योपनिषते प्राजापत्यो हारुणिस्वपर्णेयः प्रजापतिं वितरमपससार किं भगवन्तः परमं वदन्तीति तस्मै प्रोवाच सत्येन वाजुरावाति सत्येनादित्यो रोचते दिवि सत्यं वाचः प्रतिष्ठा सत्ये सर्वं प्रतिष्ठितं तस्मात् सत्यं परमं वदन्ति तपसा देवा देवतामग्र आयन्तप सर्षयस्व वरन्वविन्दं तपसा सपत्नान् प्रणुदा पारातीस्तपसि सर्वं प्रतिष्ठितं तस्मात् तपः परमं वदन्ति दमेन दान्ताः कल्पिषमवधोन्नं दमेन ब्रह्मचारिणः सुवरगच्छन्दमो भूतानान्तराधर्षन्दमे सर्वं प्रतिष्ठितं तस्मात् दमः परमं वदन्ति शमेन शान्ताश्चिवमाचरन्ति शमेन नागं मुनयोन्वविन्दं क्षमो भूतानान्तराधर्षं च मे सर्वं प्रतिष्ठितं तस्मात् क्षमः परमं वदन्ति दानं यज्ञानां वरोधौ दक्षिणालोके दातारकं सर्वभूतान्युपजीवन्ति दानेन रातेरपानुदं ददानेन द्विषन्तो मित्रा भवन्ति दाने सर्वं प्रतिष्ठितं तस्मात् दानं परमं वदन्ति धर्मो विश्वस्य जगतः प्रतिष्ठा लोके धर्मिष्ठं प्रजा उपसर्पन्ति धर्मेण पापमपनुदति धर्मे सर्वं प्रतिष्ठितं तस्मात् धर्मं परमं वदन्ति प्रजननं वै प्रतिष्ठा लोके साधु प्रजायास्तं तन्वनः पितृणामृणो भवति
तदेव तस्या अरणं तस्मात् प्रजननं परमं वदं त्यज्ञयो वै त्रयी विद्या देवयानः पन्थागारकपत्यरक्पृथिवे रथं धरमन्वाहार्जपचनं यजुरन्तरिक्षं वामदेव्यमाहवनीयः सा वसुभर्गो लोको बृहत्तस्मादग्नेन् परमं वदं त्यज्ञहोत्रगुं सायं भ्रातर् ग्रहाणां निष्कृतस्पृष्टगं सुहतं यज्ञक्रतूना प्रायणगं सुवर्गस्य लोकस्य ज्योतिस्तस्मादग्निहोत्रं परमं वदन्ति यज्ञ इति यज्ञेन हि देवादिवङ्गता यज्ञेनासुरा रपानुदन्त यज्ञेन त्विषन्तो मित्रा भवन्ति यज्ञे सर्वं प्रतिष्ठितं तस्माद्यज्ञं परमं वदन्ति मानसं वै प्राजापत्यं पवित्रं मानसेन मनसा साधु पश्यति मानसा ऋषयः प्रजा असृजं तमानसे सर्वं प्रतिष्ठितं तस्मान्मानसं परमं वदन्ति न्यास इत्याहुर्मनीषिणो ब्रह्माणं ब्रह्मा विश्वः कथमस्वयंभः प्रजापतिः संवत्सरयते संवत्सरोऽसावादित्यो य एष आदित्ये पुरुषः स परमेष्ठी ब्रह्मात्मा याभिरादित्यस्तपति रश्मिभिस्तावः पर्जन्यो वर्षते पर्जन्येनौषधि वनस्पतयः प्रजायन्त ओषधि वनस्पतिभिरन्नं भवत्यन्नेन प्राणाः प्राणेर्बलं बलेन तपस्तपसा श्रद्धा श्रद्धया मेधा मेधया मनीषा मनीषया मनो मनसा शान्तिश्चान्त्या चित्तं चित्तेन स्मृतिर्गस्मृत्या स्मार्गस्मारेण विज्ञानं विज्ञानेन आत्मानं वेदयति तस्मादन्नं ददान् सर्वाण्येतानि ददात्यन्ना प्राणा भवन्ति भूतानां प्राणैर्मनो मनसश्च विज्ञानं विज्ञानादानन्दो ब्रह्म योनिस्सवा एष पुरुषः पञ्चधा पञ्चात्मा येन सर्वमिदं प्रोतं पृथिवीञ्चान्तरिक्षं च द्यौश्च दिशश्च वान्तरदिशाश्च स वै सर्वमिदं जगत्स भूतकं स भव्यं जिज्ञासक्लृप्ता प्रतचारयिष्ठा श्रद्धा सत्यामहस्वां तपसो परिष्टाज्ञात्वा तमेवं मनसा हृदा च भूयो न मृत्युमुपयाहि विद्वान् तस्मान्न्यासमेषा तपसामतिरिक्तमाहुर्वसुरन्वो विभोरसि प्राणे त्वमसि संधाता ब्रह्मन् त्वमसि विश्वधृत्तेजोदास्त्वमस्यग्निरसि वर्चोदास्त्वमसि सूर्यस्य द्युम्नोदास्त्वमसि चन्द्रमसवुपयाम गृहीतोऽसि ब्रह्मणे त्वमहसवोमित्यात्मानं युञ्जेतैतद्वै महोपनिषदं देवानाङ्गक्यं य एवं वेद ब्रह्मणो महिमानमाप्नोति तस्मात् ब्रह्मणो महिमानमित्योपनिषत्।